ॐ श्री बजरंगरक्षा स्तोत्रम्। प्रणम्य श्रीरामदूतं वज्रदेहं महाबलं सर्वरक्षाकरं वीरं वन्देऽहं मारुतात्मजं। वज्रंगो मे शिरः पातु ललाटं पवनात्मजः। नेत्रे मे अंजनीसूनुः कर्णौ पातु महावीर्यवान्। नासां पातु हनुमान् मे मुखं पातु रघुप्रियः। जिह्वां पातु महातेजाः कण्ठं पातु कपिध्वजः। स्कन्धौ पातु महाबाहुः भुजौ पातु महाबलः। करौ पातु रणे शूरो हृदयं पातु भीमविक्रमः। उदरं पातु वीरात्मा नाभिं पातु महाकपिः। कटिं पातु महावीरः शक्तिनी पातु पावनः। उरु पातु महाकायो जानुनी पातु लंघनः। जङ्घे पातु महावेगः पादौ पातु हरिप्रियः। भूतप्रेतपिशाचादि यक्षराक्षस संभवात् अपस्मारभयात् दूरात् पातु मां मारुतात्मजः। ग्रहपीडाभयात् भीतात् विषशस्त्राग्निसंभवात् जलस्थलभयात् दूरात् पातु मां अंजनीसुतः। आपद्भयात् नित्यं मे शत्रुच्छेदभयात् तथा राजदण्डभयात् घोरात् पातु मां रामसेवकः। विघ्नबाधाप्रशमनं क्लेशदुःखनिवारणं हनुमन्तं स्मरे नित्यं। रक्षार्थं सर्वकर्मसु रामनाम समायुक्तं। ध्यानयुक्तं दृढव्रतं यं स्मरेत् वज्रंगाख्यं तं बाधा नाभिभावयेत्। एवं स्तोत्रं सदा पठ्यं हनुमद्भक्तिवर्धनं। रक्षार्थं सर्वदा नित्यं वज्रंगबलप्रदम्। प्रणम्य श्रीरामदूतं वज्रदेहं महाबलं सर्वरक्षाकरं वीरं वन्देऽहं मारुतात्मजं। वज्रंगो मे शिरः पातु ललाटं पवनात्मजः। नेत्रे मे अंजनीसूनुः कर्णौ पातु महावीर्यवान्। नासां पातु हनुमान् मे मुखं पातु रघुप्रियः। जिह्वां पातु महातेजाः कण्ठं पातु कपिध्वजः। स्कन्धौ पातु महाबाहुः भुजौ पातु महाबलः। करौ पातु रणे शूरो हृदयं पातु भीमविक्रमः। उदरं पातु वीरात्मा नाभिं पातु महाकपिः। कटिं पातु महावीरः शक्तिनी पातु पावनः। उरु पातु महाकायो जानुनी पातु लंघनः। जङ्घे पातु महावेगः पादौ पातु हरिप्रियः। भूतप्रेतपिशाचादि
यक्षराक्षससम्भवात् अपस्मारभयात् दूरात् पातु मां मारुतात्मजः ग्रहपीडाभयात् भीतात् विषशस्त्राग्निसम्भवात् जलस्थलभयात् दूरात् पातु माम् अञ्जनीसुतः आपद्भयात् नित्यं मे शत्रुच्छेदभयात् तथा राजदण्डभयात् घोरात् पातु मां रामसेवकः विघ्नबाधाप्रशमनं क्लेशदुःखनिवारणं हनुमन्तं स्मरेन् नित्यं रक्षार्थं सर्वकर्मसु रामनामसमायुक्तं ध्यानयुक्तं दृढव्रतं यं स्मरेत् वज्रङ्गाख्यं तं बाधा नाभिभावयेत् एवं स्तोत्रं सदा पठ्यं हनुमद्भक्तिवर्धनं रक्षार्थं सर्वदा नित्यं वज्रङ्गबलप्रदम् प्रणम्य श्रीरामदूतं वज्रदेहं महाबलं सर्वरक्षाकरं वीरं वन्देऽहं मारुतात्मजं वज्रङ्गो मे शिरः पातु ललाटं पवनात्मजः नेत्रे मे अञ्जनीसूनुः कर्णौ पातु महावीर्यवान् नासां पातु हनुमान् मे मुखं पातु रघुप्रियः जिह्वां पातु महातेजाः कण्ठं पातु कपिध्वजः स्कन्धौ पातु महाबाहुः भुजौ पातु महाबलः करौ पातु रणे शूरो हृदयं पातु भीमविक्रमः उदरं पातु वीरात्मा नाभिं पातु महाकपिः कटिं पातु महावीरः शक्तिनी पातु पावनः उरु पातु महाकायो जानुनी पातु लङ्घनः जङ्घे पातु महावेगः पादौ पातु हरिप्रियः भूतप्रेतपिशाचादि यक्षराक्षससम्भवात् अपस्मारभयात् दूरात् पातु मां मारुतात्मजः ग्रहपीडाभयात् भीतात् विषशस्त्राग्निसम्भवात् जलस्थलभयात् दूरात् पातु माम् अञ्जनीसुतः आपद्भयात् नित्यं मे शत्रुच्छेदभयात् तथा राजदण्डभयात् घोरात् पातु मां रामसेवकः विघ्नबाधाप्रशमनं क्लेशदुःखनिवारणं हनुमन्तं स्मरेन् नित्यं रक्षार्थं सर्वकर्मसु रामनामसमायुक्तं ध्यानयुक्तं दृढव्रतं यं स्मरेत् वज्रङ्गाख्यं तं बाधा नाभिभावयेत् एवं स्तोत्रं सदा पठ्यं हनुमद्भक्तिवर्धनं रक्षार्थं सर्वदा नित्यं वज्रङ्गबलप्रदम् प्रणम्य श्रीरामदूतं वज्रदेहं महाबलं सर्वरक्षाकरं वीरं वन्देऽहं मारुतात्मजं वज्रङ्गो मे शिरः पातु
ललाटं पवनात्मजः नेत्रे मे अञ्जनीसूनुः कर्णौ पातु महावीर्यवान् नासां पातु हनुमान् मे मुखं पातु रघुप्रियः जिह्वां पातु महातेजाः कण्ठं पातु कपिध्वजः स्कन्धौ पातु महाबाहुः भुजौ पातु महाबलः करौ पातु रणे शूरो हृदयं पातु भीमविक्रमः उदरं पातु वीरात्मा नाभिं पातु महाकपिः कटिं पातु महावीरः शक्तिनी पातु पावनः उरु पातु महाकायो जानुनी पातु लङ्घनः जङ्घे पातु महावेगः पादौ पातु हरिप्रियः भूतप्रेतपिशाचादि यक्षराक्षससम्भवात् अपस्मारभयात् दूरात् पातु मां मारुतात्मजः ग्रहपीडाभयात् भीतात् विषशस्त्राग्निसम्भवात् जलस्थलभयात् दूरात् पातु माम् अञ्जनीसुतः आपद्भयात् नित्यं मे शत्रुच्छेदभयात् तथा राजदण्डभयात् घोरात् पातु मां रामसेवकः विघ्नबाधाप्रशमनं क्लेशदुःखनिवारणं हनुमन्तं स्मरे नित्यं रक्षार्थं सर्वकर्मसु रामनामसमायुक्तं ध्यानयुक्तं दृढव्रतं यं स्मरेत् वज्रङ्गाख्यं तं बाधानाभिभावयेत् एवं स्तोत्रं सदा पठ्यं हनुमद्भक्तिवर्धनं रक्षार्थं सर्वदा नित्यं वज्रङ्गबलप्रदम् प्रणम्य श्रीरामदूतं वज्रदेहं महाबलं सर्वरक्षाकरं वीरं वन्देऽहं मारुतात्मजं वज्रङ्गो मे शिरः पातु ललाटं पवनात्मजः नेत्रे मे अञ्जनीसूनुः कर्णौ पातु महावीर्यवान् नासां पातु हनुमान् मे मुखं पातु रघुप्रियः जिह्वां पातु महातेजाः कण्ठं पातु कपिध्वजः स्कन्धौ पातु महाबाहुः भुजौ पातु महाबलः करौ पातु रणे शूरो हृदयं पातु भीमविक्रमः उदरं पातु वीरात्मा नाभिं पातु महाकपिः कटिं पातु महावीरः शक्तिनी पातु पावनः उरु पातु महाकायो जानुनी पातु लङ्घनः जङ्घे पातु महावेगः पादौ पातु हरिप्रियः भूतप्रेतपिशाचादि यक्षराक्षससम्भवात् अपस्मारभयात् दूरात् पातु मां मारुतात्मजः ग्रहपीडाभयात् भीतात् विषशस्त्राग्निसम्भवात् जलस्थलभयात् दूरात् पातु माम् अञ्जनीसुतः आपद्भयात् नित्यं
नित्यं मे शत्रुच्छेदभयात् तथा राजदण्डभयात् घोरात् पातु मां रामसेवकः विघ्नबाधाप्रशमनं क्लेशदुःखनिवारणं हनुमन्तं स्मरे नित्यं रक्षार्थं सर्वकर्मसु रामनामसमायुक्तं ध्यानयुक्तं दृढव्रतं यं स्मरेत् वज्रङ्गाख्यं तं बाधा नाभिभावयेत् एवं स्तोत्रं सदा पठ्यं हनुमद्भक्तिवर्धनं रक्षार्थं सर्वदा नित्यं वज्रङ्गबलप्रदम् प्रणम्य श्रीरामदूतं वज्रदेहं महाबलं सर्वरक्षाकरं वीरं वन्देऽहं मारुतात्मजं वज्रङ्गो मे शिरः पातु ललाटं पवनात्मजः नेत्रे मे अञ्जनीसूनुः कर्णौ पातु महावीर्यवान् नासां पातु हनुमान् मे मुखं पातु रघुप्रियः जिह्वां पातु महातेजाः कण्ठं पातु कपिध्वजः स्कन्धौ पातु महाबाहुः भुजौ पातु महाबलः करौ पातु रणे शूरो हृदयं पातु भीमविक्रमः उदरं पातु वीरात्मा नाभिं पातु महाकपिः कटिं पातु महावीरः शक्तिनी पातु पावनः उरु पातु महाकायो जानुनी पातु लङ्घनः जङ्घे पातु महावेगः पादौ पातु हरिप्रियः भूतप्रेतपिशाचादि यक्षराक्षससम्भवात् अपस्मारभयात् दूरात् पातु मां मारुतात्मजः ग्रहपीडाभयात् भीतात् विषशस्त्राग्निसम्भवात् जलस्थलभयात् दूरात् पातु माम् अञ्जनीसुतः आपद्भयात् नित्यं मे शत्रुच्छेदभयात् तथा राजदण्डभयात् घोरात् पातु मां रामसेवकः विघ्नबाधाप्रशमनं क्लेशदुःखनिवारणं हनुमन्तं स्मरे नित्यं रक्षार्थं सर्वकर्मसु रामनामसमायुक्तं ध्यानयुक्तं दृढव्रतं यं स्मरेत् वज्रङ्गाख्यं तं बाधा नाभिभावयेत् एवं स्तोत्रं सदा पठ्यं हनुमद्भक्तिवर्धनं रक्षार्थं सर्वदा नित्यं वज्रङ्गबलप्रदम्